सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद दशक 45 बाललीला श्लोक 6-10 तदनु चरणचारी निलयतति सुखेलन बालचापल्यशाली भवन सुख विडालान वत्सकांचानुधावन कथमपि कृतहासैः गोपकैर्वारितो भू तदनुचरणचारी दारकैसाकमारान् निलयतति सुखेलन् बालचापल्यशाली भवनसुखविडालान् वत्सकांचानुदावन् कथमपि कृतहासैः गोपकैर्वारितो भू। हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्दाकुलानित्यमासन् हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुलनित्यमासन् प्रतिनवनवनीतम् गोपिका दत्तमिच्छन्
गोपिका दत्तमिच्छन् गोपिका दत्तमिच्छन् कलपदमुपगायन् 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 कोमलं क्वापि नित्यन् कोमलं क्वापि नित्यन् कोमलं क्वापि नित्यन् सदय युवति लोकैः सदय युवति लोकैः सदय युवति लोकैः अर्पितं सर्पिरश्नन् अर्पितं सर्पिरश्नन् अर्पितं सर्पिरश्नन् क्वचन नव विपक्वम् क्वचन नव विपक्वम् क्वचन नव विपक्वम् दुग्धमप्याबिभस्त्वम् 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 प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नित्यन् सदय युवति लोकैः अर्पितं सर्पिरश्न क्वचन नव विपक्वं दुग्धमप्याबिभस्त्वम्। मम खलु बलिगेः मम खलु बलिगेः मम खलु बलिगेः याचनं जातमास्ताम् याचनं जातमास्ताम् याचनं जातमास्ताम् इह पुनरबलानाम् इह पुनरबलानाम् इह पुनरबलानाम् अग्रतो नैव कुर्वे अग्रतो नैव कुर्वे अग्रतो नैव कुर्वे इति विहितमतिः किम् इति विहितमतिः किम् इति विहितमतिः किम् देव संत्यज्य याञ्चाम् देव संत्यज्य याञ्चाम् देव संत्यज्य याञ्चाम् दधिघृतमहरस्त्वम् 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 चारुणा चोरनेन चारुणा चोरनेन चारुणा चोरनेन मम खलु बलिगेः याचनं जातमास्ता इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमतिः किम् देव संत्यज्य याचाम् दधिघृतमहरस्त्वम् चारुणा चोरनेन तव दधिघृतमोषे तव दधिघृतमोषे तव दधिघृतमोषे घोषयोषाजनानां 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 अभजत हृदि रोषो अभजत हृदि रोषो अभजत हृदि रोषो नावकाशं न शोकः नावकाशं न शोकः नावकाशं न शोकः हृदयमपि मुषित्वा हृदयमपि मुषित्वा
मुषित्वा हर्षसिन्धौ न्यदास्त्वम् समयरोगान् वातगेहाधिनाथ तव दधिकृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यदास्त्वम् समम क्षमयरोगान् वातगेहादिनाथ कर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंद। लाइक शेयर एंड सब्सक्राइब टू आन्मीक सारन।